नमस्ते प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। विश्ववाणिज्यरङ्गे निर्णायकस्थानम् आवहत् पनामा कनाल् सम्बन्धित प्रबन्ध उत्तरदायित्वं हाङ्काङ्ग् आस्थान चैना संघं विरुद्ध्य पनामा सर्वकारः निर्णयः कृतवान् अस्ति। तत्स्थाने च वस्तूनां नियन्त्रण उत्तरवादित्वं च डेन्मार्क् राष्ट्र आस्थान ए.पी. मुल्लर् मश्रक् स्विट्जर्लैण्ड् आस्थान मेडिटेरियन् संघाभ्याम् अदात्। पनामा नौनिस्थाने प्रवर्तमान बाल्बोवा निस्थानस्य उत्तरदायित्वं डेन्मार्क् मेश्क् संघः, क्रिस्टोबल् निस्थानस्य उत्तरदायित्वं स्विट्जर्लैण्ड् मेडिटेरियन् संघः च विभज्य कुरुतः स्तः। पनामा सर्वकारस्य ईदृश निर्णयः चैना राष्ट्रस्य महत् पराजयं US राष्ट्रपतेः ट्रम्प् महोदयस्य महाविजयं च सम्मानितम् अस्ति। कुप्रसिद्ध मेक्सिको उन्मादकवस्तुराज्ञः एल् मेन्जो महोदयस्य हत्यायाः परं सञ्जातं विस्फोटन अन्तरीक्षं मेक्सिको राष्ट्रे सर्वत्र तथा इतर ലാറ്റിൻ അമേരിക്ക രാഷ്ട്रेषु च व्यापृतम् अस्ति। विश्वपादकन्दुकमत्सरस्य समारोहे सम्पत्स्यमाने सति एल् मेन्जो महोदयस्य हत्या फिफा पादकन्दुकसङ्घस्य बहून् प्रतिसन्धीन् जनयति। अमेरिका कनाडा राष्ट्रेण साकं सह आतिथेयत्वं वहन्तः मेक्सिको राष्ट्रस्य अवस्था कलापात् परं कलुषिता एव वर्तते। संघर्षपश्चात्तले राष्ट्रे रविवारे समापन्नाः चतस्रः पादकन्दुकक्रीडाः ततः परिवर्तिताः। बुधवासरे सम्पत्स्यमानं मेक्सिको देशीयपादकन्दुकसङ्घस्य सौहृदमत्सरमपि परित्यक्तम् अस्ति। अतः एव आगामिनि जून् जुलै मासयोः सम्पत्स्यमानयोः विश्वपादकन्दुकक्रीडयोः सुरक्षाभीषणिः अपि जायते। धन्यवादः।